ॐ नमो भगवते वासुदेवाय। द्वादशस्कन्धः अथ नवमोऽध्यायः। सूत उवाच, संस्तुतो भगवानित्थं मार्कण्डेयेन धीमता नारायणो नरसखः प्रीत आह भृगुद्वहम्। श्रीभगवानुवाच, भो ब्रह्मर्षिवर्यासि सिद्ध आत्मसमाधिना मयि भक्त्या न पायिन्या तपः स्वाध्याय संयमैः। वयं ते परितुष्टाः स्म त्वद्बृहद्व्रतचर्यया, वरं प्रतीच्छ भद्रं ते वरदेशादभीप्सितम्। ऋषिरुवाच, जितं ते देवदेवेश प्रपन्नार्तिहराच्युत, वरेणैतावतालं नु यद्भवान् समदृश्यत। गृहीत्वा जादयो यस्य श्रीमत्पादाब्जदर्शनं, मनसा योगपक्वेन स भवान्मेक्षगोचरः। अथाप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणि, द्रक्षे मायां यया लोकः सपालो वेदसद्भिदाम्। सूत उवाच, इति दितोर्चितः काम मृषिणा भगवान् मुनि, तथेति सस्मयन् प्रागाद् बदर्याश्रममीश्वरः। तमेव चिन्तयन्नर्थ मृषिः स्वाश्रम एव सः, वसन्नग्न्यर्कसो माम्बु भूवायुवियदात्मसु। ध्यायन् सर्वत्र च हरिं भावद्रव्यैरपूजयत्, क्वचित् पूजां विसस्मार प्रेमप्रसरसंप्लुतः। तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रातटे मुनेः, उपासीनस्य संध्यायां ब्रह्मन् वायुरभून्महान्। तं चण्डशब्दं समुदीरयन्तं बलाहका अन्वभवन् करालाः, अक्षस्थविष्ठा मुमुचुस्तदिद्भिः स्वनन्त उच्चैरभिवर्षधाराः। ततो व्यदृश्यन्त चतुः समुद्राः, समन्ततः क्ष्मातलमाग्रसन्तः। समीरवेगोर्मिभिरुग्रनक्र महाभयावर्तगभीरघोषाः। अन्तर्बहिश्चाद्भिरतिद्युभिः खरैः, सतः रदाभिरुपतापितं जगत्। चतुर्विधं वीक्ष्य सहात्मना मुनिर्जलाप्लुतां क्ष्मां विमनाः समत्र सत्। तस्यैवमुद्वीक्षत ऊर्मिभीषणः प्रभञ्जनाघूर्णितवार्महार्णवः। आपूर्यमाणो वरसद्भिरम्बुदैः, क्ष्मामाप्यधाद्वीपवरसाद्रिभिः समम्। सक्ष्मान्तरिक्षं सदिवं सभागणं, त्रैलोक्यमासीत् सह दिग्भिराप्लुतम्। स एक एवोर्वरितो महामुनिर्बभ्रामवेक्षेप्य जटा जडान्धवत्। क्षुत्रित्परीतो मकरैस्तिमिङ्गिलै, रूपद्रुतो वीचिनभस्वताहतः। तमस्य पारे पतितो भ्रमन्दिशो न वेदखं गां च परिश्रमेशितः। क्वचिद् गतो महावर्ति तरलैस्ताडितः, क्वचित् यादोभिर्भक्ष्यते क्वापि
स्वयमन्योन्यघाति क्वचिच्छोकं क्वचिन्मोहं क्वचिद्दुःखं सुखं भयं क्वचिन्मृत्युमवाप्नोति व्याध्यादिभिरुतार्दितः। अयुतायुतवर्षाणां सहस्राणि शतानि च व्यतीयुर्भ्रमतस्तस्मिन् विष्णुमायावृतात्मनः। स कदाचिद्भ्रमस्तस्मिन् पृथिव्याः ककुदिद्विजः न्यग्रोधपोतं ददृशे फलपल्लवशोभितम्। प्रागुत्तरस्यां शाखायां तस्यापि ददृशे शिशुं शयानं पर्णपुटके ग्रसन्तं प्रभयातमः। महामरकतश्यामं श्रीमद्वदनपङ्कजं कम्बुग्रीवं महोरसकं सुनाशं सुन्दरभ्रुवं श्वासैजदलकाभातं कम्बुश्रीकर्णदाडिमं विद्रुमाधरभासे षट्छोणायितसुधास्मितं पद्मगर्भारुणापाङ्गं हृद्यहासावलोकनं श्वासैजद्वलिसंविघ्न निम्ननाभिदलोदरं चार्वङ्गुलिभ्यां पाणिभ्या मुन्नीयचरणाम्बुजं मुखे निधाय विप्रेन्द्रो धयन्तं वीक्ष्य विस्मितः। तद्दर्शनाद्वीतपरिश्रमो मुदा प्रोत्फुल्लहृत्पद्मविलोचनाम्बुजः प्रहृष्टरोमाद्भुतभावसङ्कितः प्रष्टुं पुरस्तं प्रससार बालकम्। तावच्छिशोर्वै श्वसितेन भार्गवः सोन्तः शरीरं मशको यथा विशत् तत्राप्यदोन्यास्तमचाष्टकृत्स्नशो यथा पुरा मुह्यदतीव विस्मितः। खम्रोदसी भगणानदृसागरान् द्वीपान् सवर्षान् ककुभः सुरासुरान् वनानि देशान् सरितः पुराकरान् खेटान् व्रजानाश्रमवर्णवृत्तयः। महान्ति भूतान्यथ भौतिकान्यसौ कालं च नानायुगकल्पकल्पनम् यत्किञ्चिदन्याद्व्यवहारकारणं ददर्श विश्वं सदिवावभासितम्। हिमालयं पुष्पवहां च तां नदीं निजाश्रमं तत्र ऋषीन् पश्यत् विश्वं विपश्यञ्च्छ्वसिताच्छिशोर्वै बहिर्निरस्तो न्यपतल्लयाब्धौ। तस्मिन् पृथिव्याः ककुदि प्ररूढं वटं च तत्पर्णपुटे शयानं तोकं च तत्प्रेमसुधास्मितेन निरीक्षितोपाङ्गनिरीक्षणेन। अथ तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि अभ्ययादति संक्लिष्टः परिष्वक्तु मधोक्षजं तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः अन्तर्दधरिषे सद्यो यथेहानि स निर्मिता। तमन्वथवटो ब्रह्मन् सलिलं लोकसंप्लवः
तिरोधाय क्षणादस्य स्वाश्रमे पूर्ववत स्थितः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम द्वादशस्कन्धे मायादर्शनम नाम नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।